नमस्ते। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। केरलप्रदेश कांग्रेस अध्यक्षस्य के सुधाकरस्य स्थाने अध्यक्षपदे कः आगच्छेत् इति चर्चा पुरोगच्छति। अडूर प्रकाश, सन्नी जोसफ, बन्नी बहनान प्रभृतीनां नामानि एव प्रथमपरिगणनायां सन्तीति सूचना। द्विवारात् पूर्वम् अडूर प्रकाश महोदयः दिल्लीदेशं गत्वा राहुल गांधी महोदयम् एतदर्थं दृष्टवान् इति च कथ्यते। भारत ब्रिटन व्यापारबन्धस्य अभिवृद्ध्यर्थं नूतनचर्चाः आरभन्ते इति श्रूयते। भारतपर्यटनकाले ब्रिटिश मन्त्रिणः निर्याताधिष्ठित 17 नूतनसमयाः प्रख्यापितवन्तः। साङ्केतिकज्ञान जीवशास्त्र मेखलायां नूतनसमयाः विशेषप्राधान्यं कल्पयन्ति च। अतीतवर्षे भारत इंग्लैंड व्यापारे केवलं 1,400 कोटि पौण्ड मूल्यस्य वर्धना एव सञ्जाता इति ब्रिटिश वित्तमन्त्री पोपी गुस्ताफ्सन न्यवेदयत् च। धर्मविद्वेषप्रसङ्गे श्री पी.सी. जॉर्ज महोदयस्य प्राग्जमानत अपेक्षा न्यायालयः निरासयत्, तं कारागृहं नीतश्च। धन्यवादः।